सरस्वती नृत्यतु वाचि मे सदा सुप्रभातं सर्वेभ्यः संस्कृतकक्षायां स्वागतं शुभस्वागतम्। अष्टमकक्षायाः आर्यभटः इति पाठस्य अभ्यासं पठन्तः स्मः। इदानीम् अभ्यासस्य अध्ययनं वयं गतकक्षायां कृतवन्तः। प्रथमः अभ्यासः आसीत् एकपदेन उत्तरत। My dear students, class 8, the name of the lesson is Aryabhata. We are discussing about the exercises in the textbook. First exercise was answer these questions in one word. We have discussed Purnavakyena Uttarata. Second exercise is answer these questions in full sentence. Third one, रेखाङ्कितानि पदानि आधृत्य प्रश्ननिर्माणं कुरुतः। प्रश्ननिर्माणं सम्यक् अध्ययनं कुर्वन्तु, यथा अस्माभिः गतकक्षायाम् एतत् सम्पादितं वर्तते। चतुर्थः अभ्यासः, मञ्जूषातः पदानि चित्वा रिक्तस्थानानि पूरयतः। Before that, let us know the meanings of these words. नौकाम बोट, पृथ्वी अर्थ, तदा then, चला मूविंग, अस्तं सेट, सूर्यः पूर्वदिशायाम् उदेति, पश्चिमदिशायां च डैश गच्छति, अस्तं गच्छति। द्वितीयः, सूर्यः अचलः, पृथिवी च चला, पृथिवी च चला। डैश स्वकीये अक्षे घूर्णति, का पृथिवी, पृथिवी स्वकीये अक्षे घूर्णति। यदा पृथिव्याः छायापातेन चन्द्रस्य प्रकाशः अवरुध्यते, तदा चन्द्रग्रहणं भवति, तदा चन्द्रग्रहणं भवति। अन्तिमं, नौकायाम् उपविष्टः मानवः नौकां स्थिराम् अनुभवति, नौकां स्थिराम् अनुभवति। पंचमः अभ्यासः, सन्धिविच्छेदं कुरुता। सन्धीनां विच्छेदः करणीयः। ग्रन्थोऽयं, ग्रन्थः अधिकम् अयं, ग्रन्थोऽयं। विसर्ग is becoming O. Instead of A, we are writing avagraha, that is yes. So yes means it is avagraha. अत्र पूर्वरूपसन्धिः, कः सन्धिः? पूर्वरूपसन्धिः। अत्र print mistake is there, my dear students. Please note down. It is not Suryachalaha, it is Suryocalaha. Suryah adhikam achalaha, Suryocalaha. Atrapi, just like Granthoyam, you have to write Suryocalaha. Suryachalaha means, let us see this word. पृथ्वी छला वर्तते। See, like this you should write. Got it? My dear students, please note down. Print mistake is there. Suryo chalaha. Should write like this. Suryo chalaha.
सूर्योचलः सूर्यः अधिकम् अचलः. If it is Suryachalah, Surya adhikam achalah, it will become Savarna Dirgha Sandhi. Tathaiva, tatha adhikam eva. A plus A किं भवति ऐ भविष्यति. वृद्धि संधिः. तथा अधिकम् एव तथैव इति वृद्धि संधिः. कालातिगामिनी, काल अधिकम् अतिगामिनी, काल अधिकम् अतिगामिनी, अ अधिकम् अ कालातिगामिनी सवर्ण दीर्घ संधिः. प्रथमोपग्रहस्य, प्रथम अधिकम् उपग्रहस्य, प्रथमोपग्रहस्य गुणसन्धिः. सूर्य अधिकम् उदयः सूर्योदयः इतिवत् अत्र गुणसन्धिः. षष्ठः अभ्यासः अस्ति. अधोलिखितानां विपरीतार्थकपदानि लिखत. विपरीतार्थकं मीन्स् विलोमपदानि, opposite. उदयः rise. What is the opposite? अस्तं. उदयः अस्तं. अचलः तस्य विलोमपदं विपरीतार्थकं पदं चलः. अचलः चलः. अंधकारः, अंधकारः तमः, तस्य विलोमपदं प्रकाशः. अंधकारः प्रकाशः. स्थिरः, स्थिरः इत्यस्य विलोमपदं चलः. स्थिरः इत्यस्य विलोमपदं चलः. समादरः, समादरः, समादरः मीन्स् रेस्पेक्ट. समादरः तिरस्कारः. समादरः विलोमपदं तिरस्कारः. आकाशस्य षष्ठी विभक्तौ अस्ति, तस्मात् पृथिव्याः, आकाशस्य पृथिव्याः इति भवति. अनन्तर अभ्यासं पश्यामः. अधोलिखितपदानां समानार्थकपदानि लिखत. इतः पूर्वं विलोमपदानि, इदानीं समानार्थकपदानि लिखामः. संसारे, संसारे अर्थात प्रपंचे. इदानीं साम्प्रति, सम्प्रति, साम्प्रतम् अथवा सम्प्रति. इदानीं सम्प्रति. वसुन्धरा, वसुन्धरा इत्यस्य समानार्थकपदम् अस्ति भूमिः, पृथिवी एवं. समीपं, समीपम् इत्यस्य समानार्थकपदं निकषा. समीपं निकषा. गणनं, गणनम् आकलनं. संख्यानाम् आकलनं महत्त्वम् आददाति इति वाक्यमस्ति. गणनम् आकलनं. राक्षसौ, राक्षसौ इति द्विवचने अस्ति. राक्षसः, राक्षसौ, राक्षसाः. राक्षसौ. दानवौ किमस्ति पुस्तके? दानवौ इति अस्ति. अन्तिम अभ्यासः. अधोलिखितानि पदानि
आधृत्य वाक्यानि रचयत. Depending upon these words, make your own sentences. Sampratam. Sampratam means now. Sampratam कोविड व्याधिः विश्वे सर्वत्र वर्तते. साम्प्रतं जनाः मुखे रक्षाकवचं धारयन्ति. साम्प्रतं विद्यालयः न प्रारभ्यते खलु. साम्प्रतं सर्वे छात्राः स्वस्वगृहेषु सन्ति. नौ साम्प्रतं वयं संस्कृतं पठामः. अवगतं. निकषा. निकषा. निकषा नाम समीपे. अवगतं. निकषा समीपे. मम गृहं निकषा उद्यानम् अस्ति. भोजनालयं निकषा क्रीडाङ्गणं वर्तते. विद्यालयं निकषा सरोवरः अस्ति. निकषा नाम समीपे. अवगतम्. अत्र द्वितीया विभक्तिः भवति. अवगतम्. एवमेव गोलगुम्मटं निकषा रैल्वे स्थानकम् अस्ति. अवगतम्. परितः. परितः means surrounding, and you should remember once again, when you use nikasha paritah, you should use dvitiya vibhakti. विद्यालयं परितः वृक्षाः सन्ति. विद्यालयं परितः उद्यानानि सन्ति. भोजनालयं परितः क्रीडाङ्गणानि सन्ति. तडागं परितः वृक्षाः सन्ति. गुडं परितः पिपीलिकाः भवन्ति. सराउण्डिङ्ग्. कन्दुकं परितः क्रीडकाः भवन्ति. अध्यापकं परितः छात्राः भवन्ति. एवं परितः सराउण्डिङ्ग्. उपविष्टः. छात्रः उपविष्टः पाठं पठति. सिटिङ्ग्. ऋषिः उपविष्टः ध्यानं करोति. अवगतम्. कर्मभूमिः. आर्यभटस्य कर्मभूमिः पाटलिपुत्रम्. मम कर्मभूमिः विजयपुरम्. खलु. यस्य कर्मभूमि वर्क प्लेस. वैज्ञानिकः. अब्दुल कलाम एकः श्रेष्ठः वैज्ञानिकः अस्ति. खलु. वैज्ञानिक साइंटिस्ट. एवं आर्यभटः अतीव सुप्रसिद्धः वैज्ञानिकः. Yes, yeah. You know many scientists. Anybody's name you can take. अथवा अहं वैज्ञानिकः भवितुम् इच्छामि. I want to be a scientist. Like this. You can make your own sentences. I have told these sentences to help you. Don't write these sentences. Please write your own sentences. स्वयं वाक्यानि लिखन्तु. लेखनस्य अभ्यासं कुर्वन्तु. भवतां शब्दशक्तिः स्वयमेव वर्धते. भवतु शुभदिनं. भवतु अनुदिनं.
गृहे एव तिष्ठन्तु स्वस्थाः जीवन्तु।